अथ जनमङ्गलस्तोत्रम्। हरिः ॐ। नमो नमः श्रीहरये बुद्धिदाय दयावते भक्तिधर्माङ्गजाताय भक्तकल्पद्रुमाय च सुगन्धपुष्पहाराद्यैर्विविधैरुपहारकैः सम्पूजिताय भक्तौघैः सिताम्बरधराय च नाम्नामष्टोत्तरशतं चतुर्वर्गमभीप्सताम् सद्यः फलप्रदं नॄणां तस्य वक्ष्यामि सत्पतेः। अस्य श्रीजनमङ्गलाख्यस्य श्रीहरयष्टोत्तरशतनामस्तोत्रमहामन्त्रस्य शतानन्दऋषिः, अनुष्टुप्छन्दः, धर्मनन्दन श्रीहरिर्देवता, धार्मिक इति बीजम्, बृहद्वदधर इति शक्तिः, भक्तिनन्दन इति कीलकम्, चतुर्वर्गसिद्ध्यर्थे जपे विनियोगः। अथ ध्यानम्। वर्णिवेशरमणीय दर्शनम् मन्दहासरुचिराननाम्बुजम् पूजितं सुरनरोत्तमैर्मुदा धर्मनन्दनमहं विचिन्तये। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरः शुद्धो राधा कृष्णेष्ट दैवतः। मरुत्सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तपःप्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्वतधरः शुद्धो राधा कृष्णेष्ट दैवतः। मरुत्सुतप्रियः काली भैरवाद्यति भीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तपःप्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्वतधरः शुद्धो राधाकृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपःप्रियः। सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः। स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्वतधरः शुद्धो राधाकृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपःप्रियः। सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः। स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्वतधरः शुद्धो राधाकृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्तैर्थिकार्चितः क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपःप्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधु विप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायण स्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मजः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्तैर्थिकार्चितः क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपःप्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधु विप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायण स्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः नियामकश्चोपशमस्थितिर्विनयवान् गुरुः अजातवैरे निर्लोभो महापुरुष आत्मजः अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः पूर्णकामसत्यवादी गुणग्राही गतस्मयः सदाचारप्रियतरः पुण्यश्रवणकीर्तनः सर्वमङ्गलसद्रूप नानागुणविचेष्टितः श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः बृहद्व्रतधरः शुद्धो राधाकृष्णेष्टदैवतः मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान् ज्ञानी परमहंसश्च तीर्थकृत्तैर्थिकार्चितः क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपःप्रियः सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः महाव्रतः साधुशीलः साधु विप्रप्रपूजकः अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः स्वामिनारायण स्वामी कालदोषनिवारकः सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः कृष्णार्चास्थापनकरः कौलधिट्कलितारकः प्रकाशरूपो निर्दम्बः सर्वजीवहितावहः भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिहृद्ब्रह्मधामा दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिस्थितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्वतधरः शुद्धो राधा कृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपःप्रियः। सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः। स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिहृद्ब्रह्मधामा दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिस्थितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्वतधरः शुद्धो राधा कृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ध्याननिष्ठस्तपःप्रियः। सिद्धेश्वरः स्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः। स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिहृद्ब्रह्मधामा दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिस्थितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मदः। अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्वतधरः शुद्धो राधाकृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तपःप्रियः। सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः। स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मजः। अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। श्रीकृष्ण श्रीवासुदेवो नरनारायणः प्रभुः। भक्तिधर्मात्मजो जन्मा कृष्णो नारायणो हरिः। हरिकृष्णो घनश्यामो धार्मिको भक्तिनन्दनः। बृहद्वतधरः शुद्धो राधाकृष्णेष्टदैवतः। मरुत्सुतप्रियः काली भैरवाद्यतिभीषणः। जितेन्द्रियो जिताहारस्तीव्रवैराग्य आस्तिकः। योगेश्वरो योगकला प्रवृत्तिरतिधैर्यवान्। ज्ञानी परमहंसश्च तीर्थकृत्यैर्थिकार्चितः। क्षमानिधिः सदोन्निद्रो ज्ञाननिष्ठस्तपःप्रियः। सिद्धेश्वरस्वतन्त्रश्च ब्रह्मविद्या प्रवर्तकः। पाषण्डोच्छेदनपटुः स्वस्वरूपाचलस्थितिः। प्रशान्तमूर्ति निर्दोषो सुरगुर्वादिमोहनः। अतिकारुण्यनयन उद्धवाध्वप्रवर्तकः। महाव्रतः साधुशीलः साधु विप्रप्रपूजकः। अहिंसयज्ञप्रस्तोता साकार ब्रह्मवर्णनः। स्वामिनारायण स्वामी कालदोषनिवारकः। सच्छास्त्रव्यसनः सद्यः समाधिस्थितिकारकः। कृष्णार्चास्थापनकरः कौलधिट्कलितारकः। प्रकाशरूपो निर्दम्भः सर्वजीवहितावहः। भक्तिसम्पोषको वाग्मी चतुर्वर्गफलप्रदः। निर्मत्सरो भक्तवर्मा बुद्धिदातातिपावनः। अबुद्धिर्ब्रह्मधाम दर्शकश्चापराजितः। आसमुद्रान्तसत्कीर्तिश्रितसंसृतिमोचनः। उदारः सहजानन्दः साध्वी धर्मप्रवर्तकः। कन्दर्पदर्पदलनो वैष्णवक्रतुकारकः। पञ्चायतन सन्मानो नैष्ठिकव्रतपोषकः। प्रगल्भो निःस्पृहः सत्यप्रतिज्ञो भक्तवत्सलः। अरोषणो दीर्घदर्शी षडुर्मि विजयक्षमः। निरहङ्कृतिरद्रोह ऋजुः सर्वोपकारकः। नियामकश्चोपशमस्थितिर्विनयवान् गुरुः। अजातवैरी निर्लोभो महापुरुष आत्मजः। अखण्डिताशमर्यादो व्याससिद्धान्तबोधकः। मनोनिग्रहयुक्तिज्ञो यमदूतविमोचकः। पूर्णकामसत्यवादी गुणग्राही गतस्मयः। सदाचारप्रियतरः पुण्यश्रवणकीर्तनः। सर्वमङ्गलसद्रूप नानागुणविचेष्टितः। इत्येतत्परमं स्तोत्रं जनमङ्गलसंहितम्। यः पठेतेन पठितं भवेद्वै सर्वमङ्गलम्। यः पठेत् शृणुयात् भक्त्या त्रिकालं श्रावयेच्च वा। एतत्तस्येतु पापानि नश्येयुः किल सर्वशः। एतत् संसेवमानानां पुरुषार्थचतुष्टये दुर्लभं नास्ति किमपि हरिकृष्णप्रसादतः। भूतप्रेतपिशाचानां डाकिनी ब्रह्मरक्षसां योगिनीनां तथा बालग्रहादीनामुपद्रवः। अभिचारो रिपुक्रूतो रोगश्चान्योऽपि उपद्रवः। अयुतावर्तनादस्य नश्यत्येव न संशयः। दशावृत्त्या प्रतिदिनम् अस्याभीष्टं सुखं भवेत्। गृहीभिश्चापि दुश्चापि पठनीयमिदं ततः। इति श्रीशतानन्दमुनिविरचितम् श्रीजनमङ्गलाख्यम् श्रीहरयष्टोत्तरशतनाम स्तोत्रम् सम्पूर्णम्। सहजानन्द स्वामी महाराजनी जय।